वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। पार्वती परमेश्वरौ नत्वा अद्यतनवर्गस्य प्रारम्भं कुर्मः। प्रथमं कालिदासस्य सूक्तिमेकां परिशील्य अग्रे विषयं प्रति आगच्छामः। तेजसां हि न वयः समीक्ष्यते। तेजसां हि न वयः समीक्ष्यते। तेजसां, तेजस् नाम अत्र बलम् इत्यर्थः। बलवतां नाम बुद्धिबलम् अस्ति, ज्ञानबलम् अस्ति। तादृशानां विषये वयं यदा पश्यामः तदा तेषां वयः कीदृशः सः, तस्य बाल्यत्वम् अस्ति किल, सः ज्येष्ठः अस्ति किल इति परिगणनां न कुर्मः। वयः न परिगण्यते यदि बुद्धिबलम् अस्ति। उदाहरणं वयं द्रष्टुं शक्नुमः। कठोपनिषदि एकः बालकः अस्ति, नचिकेतस् इति। सः यमसदनं गच्छति, तत्र यमधर्मेण सह संभाषणं करोति। तदा सः आत्मविचारविषये प्रश्नं पृच्छति। भवान् लघुबालकः किल, एतादृशं प्रश्नं मा पृच्छतु, अन्य विषयं पृच्छतु इति तस्य श्रद्धां यातुं पृच्छति धर्मराजः। किन्तु नचिकेतस् पौनःपुण्येन आत्मविचारविषये एव पृच्छति। अनन्तरं तस्य श्रद्धां ज्ञात्वा, आग्रहं ज्ञात्वा यमधर्मः आत्मतत्त्वम् उक्तवान् इति कठोपनिषदि अस्ति। भक्तप्रह्लादः तस्य भक्तिं ज्ञात्वा साक्षात् नारायणः स्तंभे नृसिंहरूपेण आगतवान्। लघुबालकः किल इति न पश्यति। एवमेव अस्माकं वेदेषु इतिहासपुराणेषु बालकाः बहवः सन्ति। बुद्धिमन्तः बालकाः, शक्तिमन्तः बालकाः। अतः एषा उक्तिः अस्माकं संस्कृतभारत्याः कार्यकर्तॄणाम् उचिता एव। कारणं वयं सर्वे बालकेन्द्राणि चालयामः। अतः एते तु लघुबालकाः किल, ते किं जानन्ति इति न चिन्तयामः। वटवः सन्ति एव, लघुबालकाः, किन्तु समर्थाः बालकाः सन्ति। तेषां सामर्थ्यं बहिरानेतुं वयं प्रयत्नं कुर्मः, अस्माकं सामर्थ्यं पक्वयामः। तद्वारा उत्तमानां संस्कृत अभिरुचि युक्तानां बालकानां निर्माणं, समाज निर्माणं कर्तुं वयं शक्नुमः। अतः वयः न
द्रष्टव्यम्। अस्तु, इदानीम् उपमा कालिदासस्य इति विषये वयं पश्यामः। अद्यतन उदाहरणे कालिदासः दिलीपस्य राज्यपरिपालन सामर्थ्यं कथम् आसीत् इति वर्णयति। दिलीपः नीतिशास्त्रं पठितवान् अस्ति। नीतिशास्त्रानुगुणं सः राज्यपरिपालनं करोति। केवलं शास्त्रज्ञानमस्ति पर्याप्तं न, प्रयोगज्ञानम् आवश्यकं भवति। तद्वारा एव वयं कार्यं साधयितुं शक्नुमः। कालिदासस्य वचनम् एवमस्ति: सम्यक् प्रयोगात् अपरीक्षितायां नीताविव उत्साह गुणेन संपत्। नीतिशास्त्रं तदनुगुणं, तदपि यथा शास्त्रे उक्तं तस्य शास्त्रस्य तत्त्वार्थं यथार्थतया ज्ञात्वा इत्यर्थः। यथा उक्तं तथा ज्ञात्वा, शास्त्रे एकमुक्तम् अन्यथा अर्थः गृहीतः प्रयोजनं न। शास्त्रार्थं तत्त्वार्थं ज्ञात्वा तस्य प्रयोगः करणीयः। कथं प्रयोगः करणीयः? सम्यक्, उत्तमतया, उचितरूपेण प्रयोगः करणीयः। यदि उचितरूपेण प्रयोगः क्रियते तदा सम्पत् रक्षितं भवति, सम्पत् वर्धते, राज्यस्य वर्धनं भवति। उत्साह गुणेन, तत्र राज्यपरिपालन दृष्ट्या नीतिशास्त्रेषु, राजनीतिशास्त्रेषु षड् उपायाः उक्ताः सन्ति। षड् उपायाः उक्ताः सन्ति। सन्धिः, विग्रहः, यानम्, आसनं, द्वैधीभावः, आश्रयः। एवं षड् उपायाः उक्ताः। एतेषां प्रयोगेन, ज्ञानेन अनन्तरं प्रयोगेन सम्पत् स्थिरा भवति, सम्पतः अभिवृद्धिः भवति। नाम राज्ये सर्वत्र कष्टं विना जनाः सुखेन भवन्ति। अतः राजनीति नीतिं ज्ञात्वा परिपालनं करोति दिलीपः। तस्मिन् अवसरे एवम् एकं श्लोकं वदति, पद्यमिदं पश्यामः। तस्य संवृतमन्त्रस्य गूढाकारेङ्गितस्य च फलानुमेयाः प्रारम्भाः संस्काराः प्राक्तना इव। तस्य दिलीपस्य प्रारम्भाः फलानुमेयाः। प्रारम्भाः नाम प्रयत्नाः। कथं दिलीपः परिपालनदृष्ट्या प्रयत्नं करोति इति साक्षात्
ज्ञातुं न शक्नुवन्ति जनाः। तस्य प्रयत्नस्य फलद्वारा एव एवं सः प्रयत्नं कृतवान् स्यात्, तस्य चिन्तनम् एवं स्यात्, अतः एव एवं कृतवान् स्यात्, एवम् अनुमानरूपेण ज्ञातुं शक्नुवन्ति। साक्षात् न अवगच्छन्ति जनाः। फलानुमेयाः प्रारम्भाः, प्रारम्भाः तस्य प्रयत्नाः। तत्र परिपालन संदर्भे समस्याः आगच्छन्ति एव। तन्निवारणार्थम् अन्यैः अमात्यैः सह चर्चां करोति। मंत्रालोचनं करोत्येव। विषयः कः इति बाह्याः न जानन्ति। रहस्यरूपेण संवृतमन्त्रस्य अत्यन्त रहस्यरूपेण समस्या का, कथं तस्य परिहारः इत्यादिकं सर्वं सः विचारं करोति। किन्तु कः निश्चयः, कथं सः चिन्तनस्य प्रयोगं करोति इत्यादिकम् अन्ये न जानन्ति एव। गूढाकारेङ्गितस्य च सामान्यम् अस्माकं स्वभावः अस्ति किल। यदा सन्तोषः अस्ति झटिति वयं प्रकटनं कुर्मः, हास्यः आगच्छति, हसामः, अस्माकं चेष्टाः एषः सन्तुष्टः अस्ति इति निवेदयन्ति एव। जनाः सुलभतया अवगच्छन्ति एव अस्माकं चेष्टां ज्ञात्वा। एवमेव दुःखमस्ति तर्हि चेष्टा प्रकटयति एव। किन्तु दिलीपः कीदृशः आसीत्? सुखं वा दुःखं वा, कष्टं वा अथवा सुलभं वा सुखं वा, तत्सर्वं मुखभावेन अथवा तस्य शरीर चलनेन संज्ञया न प्रकटयति। जनाः तेन कारणेन किम् अभवत्, कथम् अस्ति, का समस्या अस्ति, तस्य परिहारः कः इत्यादिकं जनाः न जानन्ति एव। किन्तु सर्वं राजकीयदृष्ट्या चिन्तनं कृत्वा, साक्षात् प्रयोगं कृत्वा तस्याः समस्यायाः परिहारं पश्यति। अनन्तरं समस्या इति श्रुतवन्तः, किन्तु समस्यायाः निवारणम् अभवत् किल, कथं निवारणं जातम् इति निवारण अनन्तरं फलं दृष्ट्वा एवं एवं कृतवान् स्यात् इति जनाः ऊहां कुर्वन्ति। फलानुमेयाः तस्य प्रारम्भाः। अतः तस्य दिलीपस्य प्रारम्भाः फलानुमेयाः, फलद्वारा एव ज्ञातुं योग्याः, ज्ञातुम् अर्हाः। नाम साक्षात् यदा सः प्रयोगं करोति जनाः न अवगच्छन्ति, न जानन्ति। नाम रहस्यरूपेण सः सर्वं करोति। राजनीति शास्त्रम् अनुसृत्य सः कार्यं करोति। तस्मिन् सन्दर्भे कालिदासः एकम् उदाहरणं ददाति। संस्काराः प्राक्तना इव। प्राक्तनाः संस्काराः इव। तत्र प्राक्तनाः नाम पूर्व जन्मनि कृताः,
पूर्व जन्मनि एकः पुण्यं कृतवान् अथवा पापं कृतवान्, अस्मिन् जन्मनि सः जानाति वा? अन्ये तस्य कर्म किम् इति जानन्ति वा? न जानन्ति एव। किन्तु यत् कर्म कृतं तस्य फलम् अस्मिन् जन्मनि सः अनुभवति, तद् दृष्ट्वा जनाः वदन्ति एषः पुण्यं कृतवान् अथवा पापं कृतवान्। पुण्यस्य फलम् अस्मिन् जन्मनि, पूर्वजन्मनि यत् पुण्यं कृतं तस्य पुण्यस्य फलम् अस्मिन् जन्मनि अनुभवति। यदा पुण्यस्य फलं किं? सुखी भवति, सन्तोषेण भवति। अतः तं दृष्ट्वा जनाः वदति, ओ एषः पूर्वस्मिन् जन्मनि पुण्यं कृतवान्, अतः एव अस्मिन् जन्मनि सुखेन निवसति इति वदन्ति। एकः बहु कष्टकरं जीवनं याति। जनाः किं वदन्ति? पूर्वस्मिन् जन्मनि सः पापं कृतवान् स्यात्, अतः एव तस्य फलरूपेण इदानीं कष्टम् अनुभवति इति। तदेव संस्कारः इति वदति। पूर्वजन्म संस्कारः पुण्यं वा भवति, नो चेत् पापं। पुण्यस्य अथवा पापस्य फलं साक्षात् पुण्यम् अहं कृतवान् अथवा पापं कृतवान् इति अस्मिन् जन्मनि वयं ज्ञातुं न शक्नुमः। कथं ज्ञातुं शक्नुमः? गतजन्मनि किं कृतम् इति अस्मिन् जन्मनि यत् अनुभूयते तद्वारा। अतः तदेव प्राक्तनाः संस्काराः इव फलानुमेयाः। प्राक्तनाः संस्काराः फलानुमेयाः। नाम फलद्वारा पुण्यस्य फलं सः इदानीम् अस्मिन् जन्मनि अनुभवति, नाम सुखेन जीवति, सुखम् अनुभवति। पापस्य फलम् अस्मिन् जन्मनि सः अनुभवति, नाम दुःखेन निवसति, दुःखम् अनुभवति। अतः सुखदुःख अनुभवेन एव वयम् ऊहां कर्तुं शक्नुमः गतजन्मनि सः किं कृतवान्, किं कर्म कृतवान् इति। सुखं वा दुःखं वा इति। सुखं तद् सुखम् अथवा दुःखं, पुण्यम् अथवा पापम् इत्यादिकं वयं ज्ञातुं शक्नुमः। अतः दिलीपस्य प्रारम्भाः फलानुमेयाः। कथमिव? प्राक्तनाः संस्काराः इव इति। अत्र प्रारम्भाः उपमेयमस्ति, संस्काराः उपमानम् अस्ति। द्वयमपि प्राक्तनाः संस्काराः उपमानम्, द्वयमपि फलानुमेयाः, फलद्वारा ज्ञातुं योग्याः। अतः तदेव सादृश्यम् इव इति उपमावाचकम् अस्ति। अतः दिलीपस्य कार्यविषये कथं सः रहस्यरूपेण करोति, कार्यं कथं साधयति इति वर्णनसन्दर्भे उचितेन उदाहरणेन अस्मान् आस्वादयति कालिदासः। संस्काराः प्राक्तनाः इव इति। वयम् एतस्य श्लोकस्य तात्पर्यम् अवगतवन्तः इति मन्ये। प्राक्तनाः इति उक्तम्। एवमेव पूर्वजन्मविषये अन्यत्र कुमारसम्भवेऽपि वर्णयति कालिदासः। पार्वती देवी पठनस्य आरंभं करोति।
यदा पठति शीघ्रं सा ज्ञानं सम्पादयति, सम्यक् अवगच्छति, तस्मिन् विषये सम्यक् ज्ञानं प्रकटयति। प्रथमवार पठनसमये एव। अतः तस्याः चातुर्यं वर्णयति, तस्य कारणं वर्णयति। इदानीं सा पठनस्य आरम्भं करोति इति न, पूर्वस्मिन् जन्मनि सा पूर्वं सम्यक् पठितवती। तेन कारणेन तस्य पठनस्य फलम् अस्मिन् जन्मनि अनुभवति इति। प्रपेदिरे प्राक्तन जन्म विद्याः, प्राक्तन जन्म विद्याः तां प्रपेदिरे इति। तां पार्वतीं विद्याः, प्राक्तन जन्म विद्याः, पूर्वस्मिन् जन्मनि यत् शास्त्रम् अधीतं, यत् ज्ञानं सम्पादितं, तत् ज्ञानम् इदानीं पार्वतीं प्रति आगच्छति। पार्वती प्राप्तवती ज्ञानं। प्रपेदिरे प्राक्तन जन्म विद्याः, कां प्रपेदिरे, तां तां पार्वतीं प्रपेदिरे। नाम यदा एकवारं पश्यति स्वयं तत्र तस्मिन् शास्त्रे विद्यमान तत्त्वार्थम् अवगच्छति। अतः विद्याः ज्ञानं स्वयं पार्वतीं प्राप्नोति इति वदति कालिदासः। सामान्य पठनेन सा पूर्वं पठितवती, इदानीं तद् ज्ञानं पुनस्मारणम् इति वदामः किल अस्माकं शिबिरेषु, एवं पुनस्मारणदृष्ट्या अस्ति इति सामान्यज्ञानं वयम् अवगच्छामः। स्पष्टतया ज्ञातुं स्वयम् आगच्छति ज्ञानं, तस्याः प्रयत्नं विना सहजतया ज्ञानम् आगच्छति इति कालिदासः वक्तुम् इच्छति। अतः कालिदासः किं करोति, उदाहरणं ददाति। हंसाः सन्ति, ते शरत्काले गंगां गच्छन्ति, स्वयं गच्छन्ति। इदानीं वयं जानीमः विदेशेषु सन्ति बहवः पक्षिणः। ते अस्माकं देशं, यत्र चेन्नै समीपे चेङ्गल्पट् इति एकं स्थानम् अस्ति, तत्र सरोवरः अस्ति, तत्र आगच्छन्ति, किञ्चित् कालं स्थित्वा अनन्तरं स्वस्वदेशं गच्छन्ति। पक्षिशरणालयः इति वदामः। अन्यदेशात् पक्षिणः गणशः आगत्य वासं कृत्वा अनन्तरं गच्छन्ति। सर्वदा आगच्छन्ति वा? उचितकाले आगच्छन्ति। अमुककाले अमुकं स्थानम् आगच्छन्ति, अनन्तरं गच्छन्ति, प्रतिगच्छन्ति इति वयं जानीमः। एवमेव शरत्कालः यदा भवति तदा गंगां गच्छन्ति हंसाः। हंसाः नाम अत्र कालिदासः मालाः इति वदति। हंसमालाः नाम हंसगणाः। गणरूपेण एव ते गच्छन्ति, क्रमेण गच्छन्ति। अतः हंसमालाः गंगां गच्छन्ति, स्वयं गच्छन्ति। कदा? शरदी, शरत्काले, शरदृतु यदा भवति तदा अन्यत्र निवसन्ति। यदा शरत्कालः भवति साक्षात् गंगाम् आगच्छन्ति हंसाः, स्वयम् आगच्छन्ति, कोऽपि न सूचयति।
स्वयम् आगच्छन्ति। यथा शरदी हंसमालाः गंगाम् आगच्छन्ति प्राप्नुवन्ति तथा प्राक्तन जन्म विद्याः तां पार्वतीं प्रवेदिते। एकमेव उदाहरणं वा? एकम् उदाहरणं दत्तवान्, तथापि तस्य मनसि संतृप्तिः नास्ति। अतः इतोपि एकम् उदाहरणं ददाति। महौषधिं नक्तम् इव आत्मभासः, नक्तम् इव आत्मभासः। महौषधि तत्र वनप्रदेशे ज्योतिर्लता इति एका अपूर्वा लता अस्ति, अद्भुता लता अस्ति। तस्याः स्वभावः कः इति चेत् रात्रिकाले यथा दीपः ज्वलति तथा ज्वलति, नाम प्रकाशयुक्ताः भवन्ति, प्रकाशं प्रकटयन्ति, प्रदर्शयन्ति, यच्छन्ति ज्योतिर्लताः। महौषधिं किन्तु प्रातःकाले पश्यति प्रकाशः एव न भवति। सूर्य आतपः भवति प्रातःकाले दिवासमये, किन्तु तस्मिन् समये औषधिं पश्यामः प्रकाशः एव न भवति। किन्तु रात्रौ प्रकाशयुक्ताः भवन्ति ज्योतिर्लताः। महौषधिं नक्तम् आत्मभासः स्वकीय प्रकाशः स्वयम् आगच्छन्ति। प्रकाशः स्वयं महौषधिं आगच्छति। यथा प्रकाशः ज्योतिर्लतां स्वयम् आगच्छन्ति तथा विद्याः प्राक्तन जन्म विद्याः पार्वतीं स्वयम् आगच्छन्ति इति उदाहरणद्वयम्। कारणम् एकं तु साक्षात् वयं पश्यामः हंसाः पक्षिणः, अन्यत् तु अपूर्व वनप्रदेशे अपूर्व औषधं भवति, औषधि, तस्य गुणं वयं न जानीमः, किन्तु सूक्ष्मरूपेण परिशीलनं कुर्मः तदा ज्ञातुं शक्नुमः। प्रातःकाले प्रकाशं न प्रकटयन्ति ज्योतिर्लताः, किन्तु रात्रौ प्रकाशं प्रकटयन्ति। प्रकाशः कुतः आगतः, कुतः आगच्छति? प्रकाशः कुतः आगतः इति चेत् स्वयं आगच्छन्ति। अतः यथा प्रकाशाः स्वयं ज्योतिर्लताम् आगच्छन्ति तथा प्राक्तन जन्म विद्याः स्वयं तां पार्वतीम् आगच्छन्ति इति उदाहरणद्वयेन स्वकीय विचारं प्रतिष्ठापयति, सम्यक् प्रतिपादयति। एकमेव उदाहरणमस्ति, पूर्वं वयं दृष्टवन्तः उपमालङ्कारे, किन्तु अनेकम् उदाहरणमस्ति। नाम उपमेयम् एकम्, उपमानम् अनेकं यदा भवति तदा मादोपमा इति पूर्वमपि वयं पठितवन्तः। अतः मादोपमा उदाहरणद्वयं। प्राक्तन जन्म विद्याः तां प्रपेदिरे इति, तां पार्वतीम्। अत्र उपमेयमस्ति
प्राक्तन जन्म विद्याः ते गच्छन्ति प्राप्नुवन्ति कां पार्वतीं किन्तु पार्वती स्थाने गंगां महौषधिम् इति द्वयं दत्तवान्। प्राक्तन जन्म विद्याः इति उपमेयस्य उपमान रूपेण यद् उदाहरणं दत्तं तत्र हंसमालाः हंसमालाः उपमेय उपमानं। द्वितीयम् उपमानम् अस्ति आत्मभासः। हंसाः स्वयं गंगां गच्छन्ति प्राप्नुवन्ति। आत्मभासः स्वयं ज्योतिर्लतां महौषधिं प्राप्नुवन्ति। उदाहरणद्वयम्। अतः अत्र प्रथमा विभक्ति अस्ति, द्वितीया विभक्ति अपि अस्ति। उपमेये उपमाने। अतः प्रधानतया प्रथमा विभक्ति अत्र प्राक्तन जन्म विद्याः तदनुगुणं यदा उपमानं पश्यामः हंसमालाः इति एकम्, अनन्तरम् आत्मभासः इति द्वितीयम्। उदाहरणद्वयम् उपमानम् अस्ति। उपमेय संबंधे ताम् इति अस्ति, तत्र पार्वतीम् इति अस्ति। पार्वती प्रपेदीरे स्वयं गच्छन्ति स्म, प्राप्नुवन्ति स्म। इदानीं हंसाः कुत्र गच्छन्ति, कुत्र प्राप्नुवन्ति? तत्र गंगां, तत्र द्वितीया गंगां तां पार्वतीम्, अत्र गंगाम्, अत्र द्वितीयम् उदाहरणमस्ति महौषधिम्। एवं स्पष्टतया उदाहरणद्वयं दत्वा स्वकीयं विचारम् अस्मान् बोधितवान् अस्ति कालिदासः। यदा प्राक्तन जन्म विद्या इति उक्तवन्तः, पूर्वस्मिन् जन्मनि का आसीत् सा? अस्मिन् जन्मनि पार्वती अस्ति। पूर्वस्मिन् जन्मनि तदपि कालिदासः पूर्वम् एकस्मिन् श्लोके उक्तवान् अस्ति, दक्षस्य कन्या भव पूर्वपत्नी। दक्षस्य पुत्री आसीत्, शिवस्य पत्नी आसीत्। तस्याः नाम किम् आसीत्? सती। सती सती योग विसृष्ट देहा। पूर्वस्मिन् जन्मनि एषा पार्वती का आसीत्? सती इति नाम्ना शिवस्य पत्नी आसीत्, दक्षस्य पुत्री आसीत्। वयं तस्य दक्ष विषये जानीमः। दक्षः त्यागं करोति। तस्मिन् सन्दर्भे जामातरं शिवं न आह्वयति। कुपिता पार्वती देवी, सती देवी पितरं पृच्छति। सः कठोरवचनैः तामपि निन्दति। तस्य अहङ्कारं ज्ञात्वा सा यागस्य नाशनं करोति। तदा योगरूपेण तस्याः देहं परित्यक्तवती इति चरित्रम् अस्ति, पुराण चरित्रम् अस्ति। अतः पूर्वं कालिदासः उक्तवान्, अतः का आसीत्? प्राक्तन जन्म विद्याः नाम प्राक्तन जन्म, पूर्वतन जन्मनि एषा पार्वती सती रूपेण आसीत्। तस्मिन् सन्दर्भे यदा दक्षस्य पुत्री आसीत्, शिवस्य पत्नी आसीत्, तस्मिन् सन्दर्भे यां विद्याम् अथवा यानि शास्त्राणि सा पठितवती, तानि शास्त्राणि
इदानीं पुनस्मारणरीत्या सुलभतया सा अवगतवती। अत्र अस्मिन् जन्मनि वयं धर्मं कुर्मः चेत् अस्माभिः सह धर्मः आगच्छति। पुण्यं वा पापं वा कुर्मः तद् अस्माभिः सह आगच्छति। अग्रिमजन्मनि तस्य फलं भवति इति। अत्र कालिदासस्य आशयः कः? विद्या अपि ज्ञानमपि अनुवर्तते। गतजन्मनि यत् ज्ञानं सम्पादितं तद् ज्ञानम् अग्रिमजन्मनि अपि भवति इति। समान चिन्तनमस्ति, विचारः अस्ति तिरुक्कुरळ् मध्ये। ஒருமைக்கண் தான் கற்ற கல்வி ஒருவர்க்கு எழுமையும் ஏமாப்புடைத்து इति। एकस्मिन् जन्मनि एकः ज्ञानं प्राप्तवान् चेत्, एकस्मिन् विषये ज्ञानं प्राप्तवान् चेत् तद् ज्ञानम् अथवा ज्ञानस्य फलं सप्तसु जन्मसु अनुवर्तते इति। अतः केवलं यस्मिन् जन्मनि वयं पठामः तस्मिन्नेव जन्मनि ज्ञानस्य फलं भवति इति न, तस्य फलम् अनुवर्तते एव। अतः पूर्वं यत् कृतं न केवलं कर्म इति न, एतत् पठनम् अध्ययनम्। अतः वयम् इदानीं संस्कृतं पठामः, संस्कृतेन व्यवहारं कुर्मः इति चेत् प्राक्तनजन्मविद्या। पूर्वस्मिन् जन्मनि अपि वयं पठितवन्तः स्युः, अतः एव तस्य फलरूपेण अस्मिन् जन्मनि अपि वयं संस्कृतपठने पाठने अभिरुचिं प्रकटयामः। अतः श्लोकद्वये अपि पूर्वतन जन्म विषये विचारः अस्ति। कुमारसम्भव श्लोके पूर्वस्मिन् जन्मनि यां विद्यां वयम् अधीतवन्तः, यत् ज्ञानं वयं प्राप्तवन्तः तद् ज्ञानम् अनुवर्तते अग्रिमजन्मनि इति। एवं कालिदासः शास्त्र सम्मतमिदस्ति। कारणं कर्मफलम् इति वदामः। वेदान्तविचारेषु कर्मफलम् इति वदामः। भगवद्गीतायामपि कर्मफलविषये अस्ति एव। अतः दिलीपस्य विषये यदा वदति पूर्वजन्म कर्म यदस्ति तस्य फलं वयम् अस्मिन् जन्मनि अनुभवामः, फलद्वारा पूर्वजन्मनि यत् कृतं किम् इति वयं जानीमः। यदा कुमारसम्भवे पार्वती देवी पूर्वस्मिन् जन्मनि सतीरूपेण यदा आसीत् तदा यत् शास्त्रज्ञानं सम्पादितवती, इदानीम् अस्मिन् जन्मनि तस्य फलम् अनुभवति। नाम एकवार स्मरणेन एव झटिति सा अवगच्छति। अतः संस्काराः सन्ति। अतः वयं निरन्तरं संस्कृतं पठामः, तदा अस्मिन् जन्मनि अपि तस्य प्रयोजनं भवत्येव, आगामिनि जन्मनि अपि तस्य प्रयोजनं भवत्येव। तदर्थं निरन्तरं वाग्देव्याः प्रार्थनां कुर्मः, निरन्तरं संस्कृतपठनं, संस्कृतपाठनं, संस्कृतकार्यकरणम् इति उचितसंस्कारस्य प्रतिष्ठापनं कुर्मः, तस्य फलं वयम् अनुभवामः इत्युक्त्वा विरवामि। नमस्कारः।